हरिः ॐ। ॐ स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। पृथग्स्वमरुतः पृशन्मातरा सुगन्धवानो विदते कुजन्मयः अग्निच्यवामनवः सूरचक्षसो विश्वेनो देव अवसागमन्यहं। भद्रं कर्णेभ्यः शृणुयाम देव, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्यं यदायु शतमेन शरदो अन्तदेवा जत्रानशकरा जरसन्तनूनां पितरासो जत पितरो भवन्ति मानव मध्यारिडिखार्थयुगान्तो अदतिर्धोरदतिरन्तरिचमदतिर्माता सा पिता स पुत्रः विश्वे देव अदतिः पञ्चजनः अदतिर्जातमदतिर्जनित्वम्। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवीः शान्तिरापः शान्तिः लोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधि। यतो जतः स्वस्मिहसि ततो नो अभ्यां करोतु सुसन्नः गुरुपजभयन्नः पशुभ्यः सुशान्ति भवतु सर्वारिष्ट शान्ति भवतु। ॐ श्रीमन्महागणाधिपतये नमः। ॐ श्रीलक्ष्मीनाराभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ वारिहर्याभ्यां नमः। ॐ सजभृद्भ्यां नमः। हरि ओं मातापितृकमलेभ्यो नमः। हरि ओं इष्टदेवताभ्यो नमः। हरि ओं कुलदेवताभ्यो नमः। हरि ओं ग्रामदेवताभ्यो नमः। हरि ओं वास्तुदेवताभ्यो नमः। हरि ओं स्थानदेवताभ्यो नमः। हरि ओं सर्वेभ्यो देभ्यो नमः। हरि ओं सर्वेभ्यो ब्राह्मणेभ्यो नमः। ॐ सिद्धय ओं सिद्धिबुद्धिदेवता श्रीमन्महागणाधिपतये नमः। ॐ श्रीगणेशभ्यां नमः।